सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि। सौभाग्यात् अद्य पुनः कारक प्रकरणम अध्यापयितुम उपस्थितोऽस्मि। ये छात्राः समयेन आगताः अस्मिन् गणे संयुक्ताः, तेषां समेषां धन्यवादाः। यथा भवन्तः जानन्ति यदद्य सप्तमी कारक प्रकरणे यद सूत्रं विद्यते यस्य च भावेन भावलक्षणम् इति सूत्रादारभ्य एव अद्य पाठः प्रचलिष्यति। तत्र यस्य च भावेन भावलक्षणमिति चतुष्पदात्मकमिदं सूत्रं, यस्य इति एकं पदं, च इति द्वितीयं पदं, भावेनिति तृतीयं पदं, भावलक्षणं समस्तम् इति चतुर्थं पदम्। एवम् आहत्य चत्वारि पदानि सन्ति अस्मिन् सूत्रे। तत्र इदं विचारणीयं यदस्मिन् सूत्रे यः भावपदः विद्यते तस्य भावपदस्य कः अर्थः। यतोहि सूत्रे अस्मिन् वारद्वयं भगवता पाणिनिना भावशब्दस्य उच्चारणं कृतं। तत्र प्रायः व्याकरणशास्त्रे प्रसिद्धमस्ति यद् भावः क्रिया। अतः भावपदेन अस्मिन् सूत्रे क्रियायाः ग्रहणं भवति। लक्षणं किं भवति? लक्षणं ज्ञापकं। लक्षणं प्रायः लक्षणं ज्ञापकमेव भवति। लक्षणस्य अपि लक्षणं विद्यते यद् ज्ञानजनकज्ञानविषयत्वं लक्षणत्वम् अथ च ज्ञानजन्यज्ञानविषयत्वं लक्ष्यत्वम्। किंतु लक्ष्यलक्षणभावः प्रायः इत्थंभूतलक्षणे कर्मप्रवचनीय संज्ञास्थले एव भवति। अत्र लक्षणं मात्र ज्ञापकमेव विद्यते। अतः भावेन भावः क्रिया यथा मया उक्तं, तो एका क्रिया यदा अपरस्याः क्रियायाः ज्ञापिका भवति तदा या क्रिया ज्ञापिका भवति तद क्रियावाचकात् सिद्धारूपक्रियावाचकात् प्रातिपदिकात् सप्तमी विभक्तिः भवति। यतोहि एतदर्थं मया उक्तं यद् सिद्धा इति क्रिया, यतोहि या क्रिया साध्याभूता भवति तस्याः क्रियायाः वाचकं यत् पदं तस्मिन् पदे सुप विभक्त्यर्थ अन्वय योग्यता न भवति। किंतु या क्रिया सिद्धारूपा क्रिया भवति, सिद्धारूपा या क्रिया तद क्रियावाचकं यत् पदं तस्मिन् पदे लिंग संख्या अन्वय कारक योग्यता भवति। लिंगस्य अथ च संख्यायाः कारकस्य च अन्वय योग्यता भवति। अतः अत्र भावपदेन क्रियायाः ग्रहणं कर्तव्यं, किंतु सिद्धारूपा क्रिया एव ग्रहणं कर्तव्यं। सिद्धारूपाया क्रिया तस्याः एव ग्रहणं कर्तव्यं। तत्र सिद्धारूपा क्रिया कथम अपरस्याः क्रियायाः ज्ञापिका भविष्यति। तो ज्ञापिका या क्रिया ज्ञापिका सा सिद्धारूपा क्रिया, यस्याः क्रियायाः ज्ञापिका भवति सापि क्रिया सिद्धारूपा एव भवति, क्वचित् च साध्यारूपापि भवति। तदेव विवरणे उक्तं यद् यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात्। यस्य क्रियया क्रियान्तरम् अन्या क्रिया इति क्रियान्तरं लक्ष्यते, ज्ञाप्यते, बोध्यते ततः अर्थात ज्ञापकी भूता या क्रिया तद क्रियावाचकं यत् पदं तस्मात् प्रातिपदिकात् सप्तमी विभक्तिः वक्तव्या। अस्य अनुशासनस्य इदमेव तात्पर्यं विद्यते। उदाहरणेन विषयः स्पष्टः भविष्यति। उदाहरणं च दत्तं यद् गोषु दुह्यमानासु गतः भवति। किम्? एका क्रिया निर्ज्ञातकाला भवति, अपरा च क्रिया अनिर्ज्ञातकाला भवति। अत्र मया किम् उक्तं? निर्ज्ञातकाला अनिर्ज्ञातकाला। पूर्वं किम् उक्तं? यद् एका क्रिया
अपरस्याः क्रियायाः ज्ञापिका। तो किम एका क्रिया अन्यस्याः क्रियायाः ज्ञापिका भवति अथवा एकक्रियाधिकरणीभूतः यः कालः सः कालः अनिर्ज्ञात क्रियायाः अधिकरणीभूतः यः कालः तस्य कालस्य ज्ञापिका भवति। अर्थात क्रियाधिकरणः कालः क्रियाधिकरणस्य कालस्य ज्ञापकः अथवा एका क्रिया अपरायाः क्रियायाः ज्ञापिका। अत्र यद् उदाहरणं दत्तं तेन उदाहरणेन इदं प्रतीयते यदि क्रिया एका क्रिया अन्यस्याः क्रियायाः नैव ज्ञापिका, किन्तु निर्ज्ञातकालक्रियायाः यः कालः सः अनिर्ज्ञातकालक्रियायाः यः कालः तस्य कालस्य ज्ञापकः भवति। उदाहरणं तु दत्तमेव। तत्र गतः इत्यत्र गम धातोः भूतकाले कर्तर्यक्ता प्रत्ययः। इदं ध्यानं दातव्यं यद् गम धातोः भूतकाले कर्तर्यक्ता प्रत्ययः विद्यते गतः इति शब्दे। दुह्यमान शब्दे दुह धातोः कर्मणि सानच् प्रत्ययः। तो दुह धातोः यदा कर्मणि सानच् प्रत्ययः तत् सानच् प्रत्ययः सर्वदा वर्तमान काले एव भवति। यतोहि लटः सत्रिसानचौ अप्रथमा समानाधिकरणे इत्यनेन सूत्रेण सानच् प्रत्ययस्य अनुशासनं भवति। तच्च अनुशासनं कर्मणि अपि भवति, कर्तरि अपि भवति, अथ च भावेपि अपि भवति। किन्तु कालं न परिच्छिद्यते, कालः न परिच्छिद्यते, सर्वदा वर्तमान काले एव सानच् प्रत्ययः। तथा च दुह्यमान इति पदे वर्तमान काल रूपार्थ बोधकः कर्मणि अर्थे सानच् प्रत्ययः। दुह धातु यतः सकर्मकः सकर्मक धातु समभिव्याहृत एक कर्मणि प्रत्ययाः भवन्ति तेषां प्रत्ययानां विषयता अर्थः भवति इति कश्चन सिद्धान्तः। सकर्मक धातु समभिव्याहृत कर्मणि प्रत्ययानां विषयता अर्थः। तत्र तो दुह्यमान इति पदस्य पूर्वं कः बोधः भवितुमर्हति इति बोधः उपपादनीयः। यावत् दुह्यमान पदस्य बोधः नैव उपपाद्यते तावद् कथं सप्तमी जाता, कथंच एका क्रिया अन्यस्याः क्रियायाः ज्ञापिका जाता अथवा कालाधिकरणीभूता या क्रिया तया क्रिया निर्ज्ञातकाल क्रियायाः ज्ञापिका कथं ज्ञापिका जाता क्रिया इति स्पष्टं नैव भविष्यति। तर्हि दुह धातोः दुह प्रपूर्णे इति प्रपूर्णार्थकः दुह धातुः सानच् प्रत्ययः कर्मणि अर्थे अर्थ च वर्तमान काले। अतः वर्तमान कालिक दोहन क्रिया वर्तमान कालिकं दोहनम इति या वर्तमान कालिक दोहन विषयता इति दुह्यमान पदस्य अर्थः जातः किम वर्तमान कालिक दोहन विषयता। तो वर्तमान कालिक दोहन विषयता महिष्याः अपि भवितुमर्हति, अजायामपि भवितुमर्हति, किन्तु अजावृत्ति या वर्तमान कालिक दोहन विषयता दोहन क्रिया अथवा अपरे अन्यस्मिन् या वर्तमान कालिक दोहन विषयता सा नग्राह्या भवति। गवि वर्तमान कालिक या दोहन विषयता तस्याः एव दोहन विषयतायाः तस्याः एव दोहन क्रियायाः ग्रहणं कर्तव्यम् इति प्रतिपादयितुम् इति बोधयितुं गोशब्दस्य उपादानं कृतम्। एवञ्च वर्तमान कालिक दोहन क्रिया वर्तमान कालिक दोहन रूपाया क्रिया तस्याः क्रियायाः विषयः कः इति बोधयितुं गोशब्दस्य उपादानम्। अतः वर्तमान कालिक दोहन क्रिया विशिष्टा का भवति गौः इति। गतः इत्यत्र भूतकालिक गमधातोः यथा भूतकाले कर्तर्यक्ता प्रत्ययः तो भूतकालिक गमनाश्रयः
तो गतः इत्यस्य अर्थः जातः भूतकालिकगमनाश्रयः, दुह्यमान इत्यस्य अर्थः जातः अर्थः संपद्यते वर्तमानकालिक दोहन क्रिया विशिष्टः या दोहन क्रिया विशिष्टा। तर्हि देवदत्तः कदा गतः इति कश्चन पूर्वपक्षः, अस्य पूर्वपक्षस्य उत्तररूपेण इदं वाक्यमस्ति गोषु दुह्यमानासु गतः इति। तो देवदत्तः कदा गतः इत्यत्र गमनानुकूल व्यापार भूतकालिक गमनानुकूल व्यापाराश्रयः देवदत्तः इति। देवदत्तः कदा गतः इति वाक्यस्य पूर्वपक्ष रूपेण उपस्थितस्य या उपस्थापितस्य वाक्यस्य अर्थः जातः यद् भूतकालिक गमनाश्रयः देवदत्तः। त इदं तु निश्चितं यद् देवदत्तः भूतकालिक गमनाश्रयः देवदत्तः गतवान् अस्ति, किन्तु अर्थात गमन देवदत्त वृत्ति या गमन क्रिया देवदत्त निष्ठा या गमन क्रिया तस्याः गमन क्रियायाः ज्ञानमस्ति, किन्तु देवदत्त वृत्ति या गमन क्रिया सा गमन क्रिया कस्मिन् काले जाता तस्याः क्रियायाः अधिकरणीभूतः कालः कः अस्ति इति कालः नैव ज्ञातः। अतः अनिर्ज्ञात काला क्रिया देवदत्त वृत्ति गमन क्रिया। अस्य प्रश्नस्य यदा उत्तरं दत्तं गोषु दुह्यमानासु तदा वर्तमानकालिक दोहन क्रिया विशिष्टाया गौः, तो गोवृत्ति या वर्तमानकालिक दोहन क्रिया तस्याः दोहन क्रियायाः यः अधिकरणः कालः सः अधिकरणः कालः ज्ञातः यत् गवां दोहनं कस्मिन् काले भवति। अतः निर्ज्ञात कालाधिकरणीभूता क्रिया विद्यते दोहन क्रिया गोवृत्ति या दोहन क्रिया सा दोहन क्रिया निर्ज्ञात कालाधिकरणीभूता क्रिया विद्यते। देवदत्त वृत्ति या गमन क्रिया सा अनिर्ज्ञात कालाधिकरणीभूता क्रिया विद्यते। तो देवदत्त वृत्ति या अनिर्ज्ञात कालाधिकरणीभूता गमन क्रिया तस्याः गमन क्रियायाः ज्ञापिका क्रिया भवति गोवृत्ति वर्तमान कालिक दोहन रूपा क्रिया। अतः गोवृत्ति या वर्तमान कालिक दोहन रूपा क्रिया विद्यते तस्याः क्रियाया सा क्रिया यतः अनिर्ज्ञात कालिक देवदत्त वृत्ति या अनिर्ज्ञात कालिक गमन क्रिया तस्याः क्रियायाः ज्ञापिका भवति। तो या क्रिया यस्याः क्रियायाः ज्ञापिका तो या क्रिया ज्ञापिका तद क्रियावाचकात् सिद्धारूप क्रियावाचकात् प्रातिपदिकात् सप्तमी। तो अत्र सिद्धारूपा क्रियावाचकं प्रातिपदिकं विद्यते दुह्यमान इति। तो अतः सिद्धारूप क्रियावाचकात् प्रातिपदिकात् दुह्यमान इति पदात् अत्र सप्तमी विभक्ति जाता। तो दुह्यमानासु गतः यतः दुह्यमान इत्यस्य यह मया अर्थः उपपादितः यद वर्तमान कालिक दोहन क्रिया विशिष्टा। तो वर्तमान कालिक दोहन क्रिया विशिष्टा या वर्तमान कालिक दोहन क्रिया विषयता गवि गोसु एव विवक्षिता। अतः अत्र गो शब्दस्य उपादानं कृतम्। तत्र विचारणीयं यद गो शब्दात् कथं सप्तमी विभक्तिः। दुह्यमान पदेन या सिद्धा रूपा क्रिया ज्ञाप्यते सा सिद्धा या दुह्यमान इति पदेन या यस्याः सिद्धा रूपायाः क्रियायाः बोधः भवति सा सिद्धा रूपा क्रिया अनिर्ज्ञात कालाधिकरणीभूता या देवदत्त वृत्ति गमन क्रिया तस्याः क्रियायाः ज्ञापिका भवति। अतः तद क्रिया ज्ञापक वाचकात् प्रातिपदिकात् भवत दुह्यमान पदात् सप्तमी। किंतु गो पदार्थ सप्तमी कथम। तो यतः गो पदार्थस्य दुह्यमान पदार्थे अभेदेन अन्वयः विद्यते। तो यतः दुह्यमान इति पदं सप्तम्यन्तम् अतः तद अभेदान्वयी यह पदार्थः तदर्थस्य वाचकं यत प्रातिपदिकं गो इति प्रातिपदिकं तस्मात् गो प्रातिपदिकादपि सप्तमी विभक्ति भवति।
यतोहि गोवृत्ति भवतु नाम गोवृत्ति दोहन क्रिया, किंतु दोहन क्रिया अधिकरणी भूतः यः कालः सः कालः एव गमन क्रियाधिकरणी भूतस्य कालस्य ज्ञापिका भवति। देवदत्त वृत्ति गमन रूपा या क्रिया तस्याः क्रियायाः अधिकरणी भूतः यः कालः तस्य कालस्य ज्ञापिका भवति। तो वस्तुतः अत्र किम् आगतं, यद् निर्ज्ञात काल क्रियायाः अधिकरणं यः कालः तस्य कालस्य निर्ज्ञात काल क्रियायाः अधिकरणः यः कालः सः कालः ज्ञापकः। यतः काले एव क्रिया जाता, काले एव क्रिया भवति, यतोहि तेषां सिद्धान्तः यद् जन्यानां जनकः कालः जगताम् आश्रयो मतः, अस्मिन् संसारे यद् किमपि कार्यं भवति तस्य समेषाम् उत्पत्तिमतां समेषां कार्याणाम् अधिकरणं कालः एव भवति। अतः भवतु कालः कालस्य ज्ञापकः, किंतु यतः काले क्रिया जाता अतः क्रियायाम् अपि ज्ञापकता स्वीकृता वर्तते। अतः गोसु दुहिमानासु गतः इति। अत्र हि गोसु दुहिमानासु गतः अधीयानेषु ब्राह्मणेषु देवदत्तः गतः इति कर्तरि प्रत्ययस्य उदाहरणम्। अधीयानेषु ब्राह्मणेषु देवदत्तः गतः। तो देवदत्तः गतः इति देवदत्त वृत्तिया गमन क्रिया, सा गमन क्रिया अनिर्ज्ञात काला क्रिया। देवदत्तः गतः इति तो निश्चितं, किंतु कस्मिन् काले गतः इति अनिर्ज्ञातम्। अस्य अनिर्ज्ञात कालाधिकरणस्य क्रियायाः ज्ञापकः भवति अधीयानेषु अध्ययनेषु वर्तमानकालिक या अध्ययन रूपा क्रिया तस्याः क्रियायाः अधिकरणः यः कालः तस्मिन् काले देवदत्तः गतः इति अत्र कर्तरि प्रत्ययः। तो कर्तरि प्रत्ययस्य उदाहरणं जातम् अधीयानेषु ब्राह्मणेषु देवदत्तः गतः। कर्मणि प्रत्ययस्य उदाहरणं जातं यद् गोसु दुह्यमानासु गतः। अत्र इदं विचारणीयं किं देवदत्तः चैत्रेषु पाचकेषु व्रजति, चैत्रेषु पाचकेषु व्रजति किम् इति वाक्यप्रयोगः, अयं वाक्यप्रयोगः भविष्यति न वा? यद्यपि भवितव्यं, किन्तु भवन्तः विचारयन्तु यद् अस्मिन् सूत्रे यद् उदाहरणं दत्तं, यानि अपि उदाहरणानि दत्तानि भगवता भाष्यकारैः, तानि सर्वाणि अपि उदाहरणानि कालवाचक प्रत्यय कालवाचकः यः प्रत्ययः तद् प्रत्यय निष्पन्नं यद् सिद्धारूप क्रियावाचकं प्रातिपदिकं तथा भूतानि एव उदाहरणानि दत्तानि। अतः उदाहरणं दृष्ट्वा केनचित् आचार्येण इयं कल्पना कृता यत् यदा कालवाचकानि प्रत्ययाः भविष्यन्ति तद् कालवाचक प्रत्यय निष्पन्नं यद् सिद्धारूप क्रियावाचकं पदं तत्पदजन्या या क्रिया या तत्पदजन्याधिकरणः यः अधिकरणीभूतः यः कालः तद् कालः यदा ज्ञापकः भविष्यति तदा एव सप्तमी। अतः चैत्रेषु पाचकेषु व्रजति इत्यादि वाक्य प्रयोगानि नैव साधुतां भजन्ति। अपरञ्च व्याख्यानं विद्यते अस्य सूत्रस्य यद् अनेन सूत्रेण किम् आयातं यद् निष्कर्षेण यद् अनिर्ज्ञातकालाधिकरणीभूता या क्रिया तस्याः क्रियायाः निर्ज्ञातकालाधिकरणीभूता या क्रिया सा क्रिया यदा ज्ञापिका भवति तदा अनेन सूत्रेण सप्तम्याः अनुशासनं भवति। किन्तु
गुणकर्माण्यत्वे सति सत्वात् इदं वाक्यमस्ति। गुणकर्माण्यत्वे सति सत्वात् एकं वाक्यमिदमस्ति। द्वितीयं वाक्यमस्ति यद यद वैयाकरणभूषणसारकारेण पंचमी का अपादान निरूपण प्रसंगे अपादानस्य यद स्वरूपम उक्तम यद विश्लेष हेतुभूत क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम। तो विश्लेष हेतुभूत क्रिया अनाश्रयत्वे सति विश्लेषाश्रयत्वम अनाश्रयत्वे इत्यत्र सप्तमी विद्यते। एवमेव गुणकर्माण्यत्वे सति सत्वात् इत्यपि सप्तमी विद्यते। अत्र का क्रिया अनिर्ज्ञात कालाधिकरणी भूता अथ च क्या का क्रिया निर्ज्ञात कालाधिकरणी भूता एन निर्ज्ञात काल क्रिया अनिर्ज्ञात कालाधिकरणी भूतायाः क्रियायाः ज्ञापिका निर्ज्ञात कालाधिकरणी भूता क्रिया स्यात् येन कारणेन सप्तमी भवेत्। अत्र हि गुणकर्माण्यत्वे सति सत्वात् इत्यत्र सत्वं नाम द्रव्यं। तो गुणकर्माण्यत्वं यत्र विद्यते तत्र सत्वं विद्यते। तो गुणकर्माण्यत्व भिन्नत्वे सति सत्वात् तो गुणकर्माण्यत्वे इत्यस्मिन् पदे या सप्तमी जाता सा सप्तमी कथम अनेन अनुशासनेन भविष्यति यतो हि यत्र न एका क्रिया अन्यस्याः क्रियायाः ज्ञापिका भवति। एवमेव विश्लेषाश्रयत्वे सति विश्लेष हेतुभूत क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् इत्यत्र विश्लेष हेतुभूत क्रियानाश्रयत्वे अनाश्रयत्व इत्यस्मिन् पदे कथम सप्तमी भविष्यति यतो हि न हि तत्र निर्ज्ञात कालाधिकरणी भूता क्रिया अनिर्ज्ञात कालाधिकरणी भूतायाः क्रियायाः ज्ञापिका भवति। तत्र केचन आचार्येण नहीं तत्र केनचित् आचार्येण इत्थं एवं भूतं पूर्वपक्षम उपस्थाप्य इत्थं समाधानं कृतं यद अनेन सूत्रेण न हि मात्र अनिर्ज्ञात काल क्रियाधिकरणी भूतस्य कालस्य यदा निर्ज्ञात कालाधिकरणी भूता क्रिया ज्ञापिका भवति तदा एव सप्तमी भवति इत्येव न हि व्याख्यानं कर्तव्यं। किन्तु यदा एकः धर्मः अन्यस्य धर्मस्य ज्ञापकः भवति तदापि सप्तमी भवति। अर्थात एकः धर्मः एकस्य धर्मस्य ज्ञानमस्ति एकः धर्मः ज्ञातः अस्ति अन्यः धर्मः ज्ञातः नास्ति। अतः अनिर्ज्ञात कालाधिकरणी भूतः यः धर्मः तस्य धर्मस्य ज्ञापकः यदा निर्ज्ञात काला